श्रीजालपादेव्यै नमः। श्रीदेव्यथर्वशीर्षम्। ॐ सर्वे वै देवा देवीमुपतस्तु काशीत्वं महादेवीति। सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तप्रकृति पुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानन्दौ अहं विज्ञाने अहं ब्रह्म ब्रह्मणि वेदितव्ये अहं पञ्चभूतानि अहमखिलं जगत् वेदोऽहं विद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसुभिः चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणा भुवौ विवर्मि अहमिन्द्राग्नि अहमश्विना भुवौ अहं सोमं त्वष्टारं पूषणं भागं ददामि अहं वेणुमुरुक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणम् अविस्मते सुप्राप्ये यजमानाय सुन्नते अहं रात्रिसङ्गमणि वसूनां चिकेतुषे प्रथमायज्ञानम् अहं शुभे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः प्रकृत्यै भद्रायै नियता प्रणतस्मदं तामग्निपर्णं तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्ये महे असुरान्नाशयित्रे ते नमः देवीं वाचमजनयन्त देवास्तं विश्वरूपा पशवो वदन्ते सा नो मन्त्रे समूर्धं दुहाना धेनुर्भागस्मानुपसुष्टुतैतु कालरात्रिं रमस्तोतं वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षद्वितरं नमामः पावनं शिवं महालक्ष्मै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्यजनि च दक्ष्यादुहिता तव तां देवा अन्वजायन्त भद्रामृतमन्दव कामो योनि कमलभद्रपाणिर्गुवा मातरिश्वाब्रमीन्द्र पुनर्गुवा सकलमया च पुरुषैषा विश्वमाता दिविद्युम् एषात्मशक्ति एषा विश्वमोहिनी पाशङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या एवं वेद सशोकं तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः शैशाष्टौ वसव शैशेकादश रुद्रा शैषा द्वादशादित्या शैषा विश्वे देवा सोमपा असोमपा च शैषा यातु दाना असुरा रक्षंसि पिशाचा यक्षा सिद्धा शैषा सत्वरजस्तमांसि शैषा ब्रह्मविष्णुरुद्ररूपिणी शैषा प्रजापतीन्द्रमनव
सैषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तं विजयं शुद्धं शरण्यं शिवदां शिवां विअधिकारसंयुक्तं भीतियोत्र समन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकचरं ब्रह्म यतयो शुद्धचेतस ध्यायन्ति परमानन्दमया ज्ञानम्बुराशय वाङ्मया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यवामसूत्रबिन्दु संयुक्तष्टात्रिदीयक नारायणेन संविष्टो वायुचाधरयुक्तद विच्चेन वाणकोणाशन् मोदानन्ददायक हृत्पुण्डरीकमद्यतं प्रातसूर्यसमप्रभाम् पाशङ्कुशधरं सौम्यं वरदाभयहस्तकं त्रिनेत्रं रक्तवसनं भक्तकामदुगं भजे नमामि तु महादेवीं महाभयविनाशिनीं महादुर्गाप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्माद् उच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्माद् उच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मात् उच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मात् उच्यते अजा एकैव सर्वत्र वर्तते तस्मात् उच्यते एका एकैव विश्वरूपिणी तस्मात् उच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्ष्या जैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकृतिदा तां दुर्गां दुर्गमां देवीं दुराचार विघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदमथर्वशीर्षं योदिते स पञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा योऽर्थं स्थापयति शतलक्षं प्रदत्त्वापि सोऽर्थसिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्यविधिस्मृत दशवारं पठेति अस्तु सद्य पापै प्रमुच्यते महादुर्गाणि तरति महादेव्या प्रसादत सायमधियाण्डो दिवसकृतं पापं नाशयति प्रातरधियाण्डो रात्रिकृतं पापं नाशयति सायं प्रातःप्रयुञ्जाण्डो अपापो भवति निशिथे तुर्यसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सन्निधिं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाशून्यं महादेवीसन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति एवं वेद इत्योपनिषत्। ॐ दुं दुर्गायै नमः।